अस्य श्री शिव रक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिव प्रीत्यर्थं शिव रक्षा स्तोत्र जपे विनियोगः चरितं देव देवस्य मा देवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायको वेतं च वक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पटेन्नरः गंगाधरः शिरः पातु पालं मर्देन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः ग्राणं पातु पुराराते मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्दरं स्थितिकन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्दौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः शक्तिनीः पातु दीनार्धशरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्बो पातु गणाधिपा चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवा एतां शिवबलोपेतां रक्षां य सुकृती पटेत् सभूत्वा सकला कामान् शिवसायुज्ञयाप्नुयात् ग्रहभूतपि साचाद्य त्रैलोके विचरन्ति ये दूरादासु पलायन्ते शिवनामाविरक्षणात् अभयङ्कारनामेदम् कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यतादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यत्तदालिकत् इति श्री याज्ञवल्क्य प्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्।